नारायणीयं दशकं 26 श्लोका 6 to 10 प्राक्टिस् त्वत्सेवाया वैभवाद्दुर्निरोधं युध्यन्तन्तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यथास्त्वं त्वत्सेवाया वैभवाद्दुर्निरोधं युध्यन्तन्तं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यौ व्यथास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोन्वगादीत्परात्मन् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोन्वगादीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैः नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् ताक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् ताक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ति त्वत्सारूप्यं प्राप्यते दीप्यते स्म हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापेशहस्ति
त्वत्सारूप्यं प्राप्यते दीप्यते स्म। एतद्वृत्तं त्वां च मां च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यं विष्णो पाहि वातालयेश। एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यं विष्णो पाहि वातालयेश। इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।